दयालोलतरङ्गाक्षी पूर्णचन्द्रनिभानना जननी सर्वलोकानां महालक्ष्मी ही हरिप्रिया। तिरुचानूर में विराजमान स्वतंत्र वीर लक्ष्मी के कार्तिक ब्रह्मोत्सव के उपलक्ष्य में दृग पर्व प्रदान करने वाले स्नपन तिरुमंजन उत्सव में समस्त दर्शकों का स्वागत है। अभी शुभारंभ ही हुआ है। स्वादिष्ट फलों के तोरण देखने को मिल रहे हैं। महालक्ष्मी के अष्टोत्तर शतनामों में आर्द्रा नाम का विशेष महत्व है। दया भरी आर्द्रा से देदीप्यमान रहने वाली दिव्य दीप्ति हमारी यही लक्ष्मी मैया है। देखिए, फूलों के रंग बिरंग फूलों के तोरण भी देखने को मिल रहे हैं। सर्वमंगला है, नित्य सुवासिनी है, इसीलिए सुअलंकृत हुआ है पूरा का पूरा मंडप और मैया भी। ये आदि लक्ष्मी कही जाती है। वह पूर्ण चंद्र की भांति शोभायुक्त सुंदर संपत कला वैभव रूपी स्वच्छ किरणों से भासित रहती है। वह मैया जिस प्रकार करुणा प्रसारित करती है वह धन्य बन जाता है जिस पर वह करुणा प्रसारित करती है। मैया का धन लक्ष्मी रूप ही नहीं, प्रकृति में विलसित अन्य विशेष नित्य वंदनीय देवता भी लक्ष्मी के स्वरूप हैं। धनर्मग्निः धनम वायुः धनम सूर्यो धनम वसुः धनमिंद्रो बृहस्पतिः वरुणम धनमश्नुते। धनमिदं जगत लोकोक्ति है। ऋग्वेद के ऋक् तथा अन्य मंत्रों से कृत श्री सूक्तम भी धन लक्ष्मी के वैभव एवं महानता को प्रकट करती है। अनंत विश्व जब शून्य ही बना हुआ था तब भी पूरे ब्रह्मांड में जो परिपूर्ण शक्ति जिसमें व्याप्त थी उसी ने पंचभूतों में अष्ट दिशाओं में अष्ट वसुओं के रूप में एकादश रुद्रों में रूपांतरित हुई थी। शिवनश्यन्तमा भव समृढिका सरस्वती शिवस्तु मध्वस्तु मन्त भूयस्ममवस्तु चित्स्मत्यवस्तस्स भूयात् योऽस्मान् द्वेष्टियञ्च भयं द्विष्मः प्रतिष्ठासि प्रतिष्ठावन्तो भूयास्त्वमा प्रतिष्ठाया प्रतिष्ठस्य भूया योऽस्मान् द्वेष्टियञ्च भयं द्विष्मः आवतवाहि भेषजं विवादवाहि यद्रपः विश्वभेषजो देवानां धूतयीयसे वाविमोवातौ वात आसिन्धोरापरावतः दक्षं मे अन्य आवातु परा न्यो वातु यद्रपः यदतो वातु गृहे मृतस्य निधिर्हितः ततो नो देहि जीवसे ततो नो देहि भेषजम् ततो नो महावहवत आवातु भेषजम् भो न हृदे प्रणआयोगं विदारिषते
गृहोऽसि तन्वा प्रपद्ये सघुस्साश्वः अयं मे अस्ति तेन प्रपद्ये भुवः प्रपद्ये सुवः प्रपद्ये भूर्भुवः सुवः प्रपद्ये वायं प्रपद्येनार्ताम् देवतां प्रपद्ये स्मनमाखनं प्रपद्ये प्रजापतेर्ब्रह्मकोशं ब्रह्म प्रपद्य ॐ प्रपद्ये अन्तरिक्षम् अपूर्वन्तरं बृहदग्नयः पर्वता यययावादस्वस्य स्वस्तिमान् त्वया स्वस्य स्वस्तिमानसानि प्राणो मृत्योर्मपतं प्राणपानौ मामाहासिष्टं मयि मेधाम् मयि प्रजा मयि यज्ञस्तेजो दधातु मयि मेधाम् मयि प्रजा मयीन्द्र इन्द्रियं दधातु मयि मेधाम् मयि प्रजा मयि सूर्यो भ्राजो दधातु परिवादमस्मानरेष्वेभिरश्विना सौभगेभिः तन्नो मित्रो वरुणो महन्तमरितिः सिन्धु पृथिवी उदद्यौः यानश्चित्र आभवतुते सदा वृधः सखा तया सजिष्ठया वृता तत्त्वा सत्यो वदाना स्वगंहिष्टमत्वसंभसः दृढचिदारुजे वसूषु नः सखीनामभिताजरतॄणा शतम्भवस्यूतिभिः वयस्वपर्णा उपसेधुरिन्द्रं प्रियमेधा ऋषयो नादमाना अपध्वन्तमोर्नुहि पूर्धिरक्षुर्मुमुग्ध्यस्मान्निधयेव बद्धाने देवीरभिष्टय आपो भवन्तु पीतये संयोरभिस्रवन्तु नः ईशानावार्याना क्षयन्ते कर्णनीना अपोयजामि भेषज सुमित्राण आपवोषधयः सन्दधर्मित्रा तस्मै भूयासुर्यो आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन महेरनाय चक्षसे यो शिवतमोरसस्तस्य भाजयते हनः उषतीरिव मातरः तस्मा अरङ्गमामभोजस्य क्षयाय जिन्वथ आवो जनयथा जनः पृथिवी शान्तसाग्निना शान्तसामि शान्ता शुचगुं शमयतु अन्तरिक्षगुं शान्तं तद्वायुना शान्तं मे शान्तगुं सुजगुं शमयतु यो शान्तसादित्येन शान्तसामि शान्ता
सुजगं शमयतु शान्तिरन्तरिक्षगं शान्तिर्ज्योत्स्यान्तिर्दिशस्य तिरवान्तरदिशा शान्तिरग्निस्यान्तिर्वायुस्यान्तिरादित्यस्य चन्द्रमा शान्तिर्नक्षत्राणि शान्तिराभस्यान्तिरोषधयश्च तिर्वनस्पतयश्च तिर्दोषान्तिरजाशान्तिरस्वस्य तिर्पुरुषस्य तिर्ब्रह्मशान्तिर्ब्राह्मणस्य तिर्देवश तिर्शान्तिर्मे अस्तु शान्तिः तजाहगिं शान्त्य सर्वशान्त्यमह्यं द्विपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः हस्ते चक्रे चतुर्थे चतपोमेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चेतानि वो तिष्ठन्तु मनो तिष्ठन्तु मामागस्त्रे चक्रे चतुर्थिश्चतपोमेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चेतानि मामादिशः उदायुषा स्वायुषो दोषधीनागुं रसेनो पर्जन्यस्य सुष्मेणोदस्थममृतागुम् अनुगच्छद्देवहितं पुरस्तात् शुक्रमुच्चरते पश्येम शरदः शतं जीवेम शरदः शतं नन्दाम शरदः शतं मोदाम शरदः शतं भवाम शरदः शतगं शृणवाम शरदः शतं प्रब्रवाम शरदः शतमजीतास्याम शरदः शतं सूर्यं दृशे उदगान् महतो नवा विभ्राजमानशरीरस्य मध्या समारुषभो लोहिता प्रसूर्यो विभस्यन् मनसा पुनादो ब्रह्मणश्चोतन्यसि ब्रह्मण आनीस्थो ब्रह्मण आपपनमसि धारितेयं पृथिवी ब्रह्मण महीधारितमेनेन महदन्तरिक्षं दिवन्दाधार पृथिवी गुंसदेवाय यदहं वेद तदहं धारयामि मामद्वेदोऽधिविश्रसते धामनिषेवाविशदागं समीचे भूतस्य भव्य यावरुक्ते सर्वमायुरयानि सर्वमायुरयानि आभिर्गीर्भिर्यदतो न ऊनमाप्यायय हरिवो वर्धमानः यदा सोदर्भ्यो महिको त्रारुगादिभोजे प्रभाजो अदधे तन्नो वाहासीते शान्ति शान्ति शीघ्रं
अधिकरणेषु अधिलोकमधिज्योतिषमधिविद्यमधिप्रथमध्यात्मम् कामः सगंहिता इत्याचक्षते अगादिलोकम् पृथिवी पूर्वरूपम् योरुत्तररूपम् आकाशसन्धिः वायुसन्धानम् इत्यधिलोकम् अदादिज्योतिषम् अग्निः पूर्वरूपम् आदित्यमुत्तररूपम् आपस्सन्धिः वैद्युतसन्धानम् इत्यधिज्योतिषम् अदादिविद्यम् आचार्यः पूर्वरूपम् अन्तेवास्युत्तररूपम् विद्यासन्धिः प्रवचनगुं सन्धानम् इत्यधिविद्या अदाधिप्रजम् माता पूर्वरूपम् विदोत्तररूपम् प्रजासन्धिः प्रजननगुं सन्धानम् इत्यधिप्रजम् अदाध्यात्मधराहनः पूर्वरूपम् उत्तराहनुरुत्तररूपम् वाक्सन्धिः वासन्धानम् इत्यध्यात्म इति मामहासगुंहिता एवमेतामहासगुंहिता व्याख्याता वेद दीयते प्रजया पशुभिः ब्रह्मवर्चसेनाद्येन सुवर्गेण लोकेन यश्छन्दसा वृषभो विश्वरूपः छन्दोभ्योऽध्यमृतात् सम्बभूव मेधया कृणोतु अमृतस्य देवधारणो भूयासं शरीरं मे विदर्शनं जिह्वा मे मधुमत्तमा ब्रह्मण कोशोऽसि मेधया पिहितः मे गोपाया वहन्ति वितन्वना ममगावश्च अन्नपाने च सर्वदा मे श्रियमावह पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा सोजने सानि स्वाहा श्रेयानुपस्य सोसानि स्वाहा तन्त्वाभगप्रविशानि स्वाहा समाभगप्रविश स्वाहा तस्मिन् सहस्रशाखे भगाहं वैमृजे स्वाहा यथा प्रवतायन्ति यथामसा अहर्जन एवं ब्रह्मचारिणः तरायन्तु सर्वतः स्वाहा पृथिवी गोधि प्रमावाय प्रमावद्य स्वाहा भूर्भुवः सुभरिति वा एतस्तिस्रो व्याहृदयः चतुर्थी महाचमस्य प्रवेदयते महायिते तद्ब्रह्म आत्मा अन्या देवता वा अयं लोकः
सुभरित्यन्तरिक्षम् सुभरित्यसो लोकाः महायित्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते भूरिति वा अग्निः भुव इति वायुः सुभरित्यादित्यः इति चन्द्रमा चन्द्रमसा वाव सर्वाणि ज्योतिषि महीयन्ते भूरिति वारुचः भुव इति सामानि सुभजिति युजगुंसि महजिति ब्रह्मा ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भुव इत्यपानः सुभरिति व्यानः इत्यन्नः अन्नेन वाव सर्वे प्राणा महीयन्ते तावायेता चतस्रश्चतुर्था चतस्रश्चतस्रो व्याहृतयः वायो वेद स वेद ब्रह्मा सर्वे मयि देवा बलिमा वहन्ति स य एषोऽन्तर्हृदय आकाशः तस्मिन् अयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके य एष स्तन इव वलम्बते इन्द्रयोनिः यत्र सौकेशान्तो विवर्तते यदीर्षकपाले भूरित्यग्नौ प्रतितिष्ठति भुव इति वायो सुभरित्यादित्ये महयिति ब्रह्मणि आप्नोति स्वराज्यम् आप्नोति मनसस्पतिम् पतिश्चक्षुष्पतिः द्रवतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्म सत्यात्म नारामम् मन आनन्दम् शान्तिसमृद्धममृतम् इति प्राचीनयोग्योपास्व दिव्यन्तरिक्षं ज्योतिषोऽवान्तरदिशा अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आपवोषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अदायात्मा प्राणो व्यानोपान उदानः समानः चक्षुस्रोत्रं मनो वाक्वगे चर्ममागुंसकुस्नावास्थिमज्जा एतदधिविधाय ऋषिवदचत् पाङ्क्तं वा इदगं सर्वम् वान्देनैव वा तद्गस्पृणोतीति ओमिति ब्रह्मा ओमितीदगं सर्वम् ओमित्येतदनुकृतिः स्म वा अप्यो श्रावयेद्याश्रावयन्ति ओमिति सामानि गायन्ति ओगं सोमिति शस्त्राणि शगुंसन्ति ओमित्यत्पर्यप्रतिकरं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्रह्मण प्रवक्ष्यन्नाह ब्रह्मोपप्नवनीति ब्रह्मैवोपाप्नोति स्वाध्याय प्रवचने च स्वाध्याय
प्रवचने च समस्य स्वाध्याय प्रवचने च समश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रञ्च स्वाध्याय प्रवचने च अतिथयश्च स्वाध्याय प्रवचने च मानुषञ्च स्वाध्याय प्रवचने च प्रजाच स्वाध्याय प्रवचने च भजनश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचाराधीतरः तपयिति तपो नित्यः परसृष्टिः स्वाध्याय प्रवचने एवेति नाको मौद्गल्यः तद्धितपस्तद्धितपः अहं वृक्षस्य रीरिव कीर्तिपृष्ठं गिरेरिव ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि रविनगो समर्चसं सुमेधामृतोक्षितः त्रिसङ्ग वेदानवचनं वेदमनुष्याचार्योऽन्ते वासिनमनुषास्ति सत्यं वद धर्मं चर स्वाध्यायान्वा प्रमदः आचार्याय प्रियन्धनमाहृत्य प्रजातन्तुं माव्यवत्सेत्सि सत्यान्न प्रमदितव्यं धर्मान्न प्रमदितव्यम् कुशलान्न प्रमदितव्यं भूत्यैन प्रमदितव्यम् स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यम् एव पितृकार्याभ्यान्न प्रमदितव्यम् मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव नान्यनवद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि नो इतराणि एके चास्मच्छ्रेयागं स ब्राह्मणाः ईशान्वयासनेन प्रश्वसितव्यम् श्रद्धया देयम् अश्रद्धया देयम् श्रिया देयम् धिया देयम् धिया देयम् संविदा देयम् अत यदि ते कर्म विचिकित्सा वा वृत्तविचिकित्सा वा स्यात् एतत्र ब्राह्मणाः सम्मर्षिणः युक्तायुक्ताः अलुक्षधर्मकामास्युः यदा ते तत्र वर्तेरन् तथा तत्र वर्तेधाः अदाभ्यादेषु एतत्र ब्राह्मणाः सम्मर्षिणः युक्तायुक्ताः अलुक्षधर्मकामास्युः यथा ते तत्र वर्तेरन् तथा तत्र वर्तेथाः अदाभ्यादेषु एतत्र ब्राह्मणाः सम्मर्षिणः युक्तायुक्ताः लोक्षधर्मकामास्युः यथा ते तेषु वर्तेरन् तेषु वर्तेथाः
वेदोपदेशः एषा वेदोपनिषत् एतदनुशासनम् एवमुपादितव्यम् एवमुचैतदुपास्यम् मित्रस्य वरुणः न भवत्वर्यमा न इन्द्रो बृहस्पतिः न विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मवादिशम् ऋतमवादिशं सत्यमवादिशम् तन्मामवीद तद्वक्तारमावीत् आवीत् वक्तारम् ॐ शान्तिश्च विश्वान्तिः भविदाप्नोति परम् तदेशाव्युक्ता सत्यं ज्ञानमनन्तं ब्रह्म यो वेद निहितं गुहायां परमे व्योमन् स्नुते सर्वान् कामान् ब्रह्मणा विपच्चितेति तस्माद्वा एतस्मादात्मन आकाश सम्भूतः आकाशात् वायुः वायोरग्निः अग्निरापः मध्यः पृथिवी पृथिव्या ओषधयः औषधीभ्योऽन्नम् अन्नात् पुरुषः एष पुरुषोन्नरसमयः तस्येदमेव शिरः अयं दक्षिणपक्षः अयमुत्तरपक्षः परमात्मा इदं पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति अन्नाद्वै प्रजा प्रजायन्ते याकाश्च पृथिवीश्रिताः अघो अन्नेनैव जीवन्ति अधैनदपि यन्ततः अन्नगुं विभूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते एवं वेदे न वा पुनवन्ति येन्नं ब्रह्मोपासते अन्नगुं विभूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते भूतानि जायन्ते जातान्यन्नेन वर्धन्ते अद्यते चिदभूतानि तस्मादन्नं तदुच्यत इति तस्माद्वा एतस्मादन्नरसमयात् अन्येन्दर आत्मा प्राणमयः तेनेश पूर्णः सः एष पुरुषविध एव तस्य पुरुषविधता अन्वयं पुरुषविधः तस्य प्राणये शिरः यानो दक्षिणपक्षः अपान उत्तरपक्षः आकाश आत्मा पृथिवी वज्रं प्रतिष्ठा प्येष श्लोको भवति प्राणं देवा अनुप्राणन्ते मनुष्या पशवश्च ये प्राणो हि भूतानां
सर्वायुषमुच्यते सर्वमेव त आयुर्यन्ते प्राणं ब्रह्मोपासते प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यत इति तस्यैष एव शरीर आत्मा यः पूर्वस्य तस्मात् प्राणमयात् अन्येन्दर आत्मा मनोमयः तेनैष पूर्णः सर्व एष पुरुषविध एव तस्य पुरुषविधता अन्वयं पुरुषविधः तस्य यजुरेव शिरः दक्षिणपक्षः वामोत्तरपक्षः आदेश आत्मा अथर्वाङ्गिरसः पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति वाचो निवर्तन्ते प्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न बिभेति कदाचनेति तस्यैष एव शरीर आत्मा यः पूर्वस्य तस्माद्वा एतस्मात् प्रणमयात् अन्येन्दर आत्मा विज्ञानमयः तेनैष पूर्णः सर्वदेश पुरुषविध एव तस्य पुरुषविधता अन्वयं पुरुषविधः तस्य श्रद्धैव शिरः ऋतं दक्षिणपक्षः सत्यमुत्तरपक्षः योग आत्मा पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति ज्ञानै यज्ञं तनुते कर्माणि तनुतेऽपि च विज्ञानं देवा सर्वे ब्रह्मज्येष्ठमुपासते विज्ञानं ब्रह्मते वेद तस्माच्चेन्न प्रमाद्यते शरीरे मनो हित्वा सर्वान् कामान् समश्नुत इति तस्यैष एव शरीर आत्मा यः पूर्वस्य तस्माद्वा एतस्मात् विज्ञानमयात् अन्येन्दर आत्मानन्दमयः तेनैष पूर्णः सर्व एष पुरुषविध एव तस्य पुरुषविधता वयं पुरुषविधः तस्य प्रियमेव शिरः मोदो दक्षिणपक्षः प्रमोदमुत्तरपक्षः आनन्द आत्मा ब्रह्मपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति असन्नेव स भवति असद्ब्रह्मेति वेद चेत् अस्तित् ब्रह्मेति चेत् वेद सन्तमेनन्ततो विदुरिति तस्यैष एव शरीर आत्मा यः पूर्वस्य प्रश्न विद्वानमुल्लोकं प्रेत्य गच्छति आह विद्वानमुल्लोकं प्रेत्य समस्नुता
ये येति सदभूतप्यत तपस्तत्त्वा जगं सर्वमसृजत यदिदं किञ्च सृष्ट्वा देवानुप्राविशते तदनुप्रविश्य भवते निरुक्तं च निरुक्तं च निलयनं च निलयनं च विज्ञानं च विज्ञानं च सत्यं च मृतं च सत्यमभवते यदिदं किञ्च तत्सत्यमिद्या चक्षते तदप्येष श्लोको भवति असत्त्वा इदमग्र आसीत् ततो वै सदजायत स्वयमकुरुता तस्मात् तत्सुकृतमुच्यत इति यद्वैतत्सुकृतं रसो वै सः यल्लत्वानन्दे भवति प्राण्यात् यदेत आकाश आनन्दो न स्यात् एषः केवानन्दयति एवैष एतस्मिन्मदस्येन निरुक्ते निलयने भयं प्रतिष्ठा विन्दते अधसो भयं गतो भवति एवैष एतस्मिन्नुदरमन्तरं कुरुते अधदस्य भयं भवति एव भयं विदुषमन्वेणस्य तरप्येष श्लोको भवति पवते ईषदिति सूर्यः मृत्युर्धावति पञ्चमदिति ईशानन्दस्यमेवागुंसा भवति युवस्य साधु युवाध्यायकः तस्येयं पृथिवी सर्वा वित्तस्य पूर्णा स्यात् शतं मानुष आनन्दाः श्रोत्रियस्य च कामः तस्य स एको देव गन्धर्वाणामानन्दः शतं देवगन्धर्वाणामानन्दाः चिरलोकलोकानामानन्दः श्रोत्रियस्य च कामः तस्य शतं विद्वान् चिरलोकलोकानामानन्दः स एक आजानयान् देवानामानन्दः श्रोत्रियस्य च कामः तस्य ते शतमाजानयान् देवानामानन्दः स एकः कर्मदेवानां देवानामानन्दः ये कर्मणा देवानपि यन्ति श्रोत्रियस्य च कामः तस्य ते ये शतं कर्म देवानां देवानामानन्दः स एको देवानामानन्दः
यस्य च कामतस्य शतं देवानामानन्दः स एक इन्द्रस्य नन्दः त्रियस्य च कामतस्य शतमिन्द्रस्य नन्दः एक बृहस्पतिरानन्दः श्रोत्रियस्य च कामहतस्य शतं बृहस्पतिरानन्दः एकः प्रजापतिरानन्दः त्रियस्य च कामहतस्य शतं प्रजापतिरानन्दः स एको ब्रह्मणानन्दः श्रोत्रियस्य च कामहतस्य यस्यायं पुरुषे यश्च सवदित्ये एकः स एवं विद् अस्माङ्गता प्रेत्या एतमन्नमयमात्मानमुपसङ्क्रामति एतं प्राणमयमात्मानमुपसङ्क्रामति एतं मनोमयमात्मानमुपसङ्क्रामति एतं विज्ञानमयमात्मानमुपसङ्क्रामति एतमानन्दमयमात्मानमुपसङ्क्रामति तदव्येदश्लोको भवति यतो वाचो निवर्तन्ते प्राप्यमनसा सह आनन्दं ब्रह्मणो विद्वान् अविवेदिकुतस्त्वनेति एतगुंहपावनतपति किमहं साधुना करवम् किमहं पापमकरवमिति मय एवं विद्वानेते आत्मानः उभे चैवैष एते आत्मानज्ञस्कृणुते एवं वेद इत्युपनिषत् भृगुर्वै वारुणिः वरुणं विदरमुपससार अधि भगवो ब्रह्मेति तस्मा एतत्प्रोवाच अन्नं प्राणं चक्षुश्रोत्रं मनोवाचमिति कुम्भोवाच यतो वा इमानि भूतानि जायन्ते न जातानि जीवन्ति यत्प्रयञ्चभिसंविशन्ति तद्विजिज्ञासस्व तद्ब्रह्मेति यवोदव्यता तदपस्तप्त्वा पद्मावती मैया को समर्पित हर कार्य 5 रात्र आगम के अनुसार प्रस्तुत होता है। अभी अभी हल्दी से मैया का श्रृंगार किया दीक्षाधारी अर्चक स्वामी ने। या देवी सर्वभूतेषु लक्ष्मी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। समस्त भूतात्माओं में लक्ष्मी के वास के कारण ही चेतना होती है। हर महत्व प्राप्त चीज़ों में ऋषियों ने लक्ष्मी का दर्शन किया। लक्ष्मी का अर्थ केवल धन है या संपदा ही नहीं है, मैया की चेतना शक्ति ही लक्ष्मी है। शून्य से सृष्टि का क्रमिक विकास हुआ था, इसीलिए इनको आदि लक्ष्मी कहा जाता है। जगत प्रसूत्यै नमः कहकर स्तुति की जाती है। आकाशात् वायुः वायुरोरग्निः अग्नेरापः आद्य पृथ्वीं पृथिव्या ओषधयः ओषधिभ्यः अन्नः अन्नात् प्रजाः।
ये क्रमिक विकास था सृष्टि का। लक्ष्मी मैया का धन रूप इस विश्व में एक भाग है। सबसे प्रथम आकाश का सृजन किया मैया ने, उसके बाद उससे वायु, फिर अग्नि और उससे आपा यानी पानी का सृजन किया। उसके उपरांत इस पृथ्वी का सृजन किया है। पृथ्वी से औषधियाँ तैयार करके जो अथर्ववेद में हमें देखने को मिलता है, ऐसी औषधि गुणों से युक्त प्रकृति का सृजन किया। उसके उपरांत अन्न जो धान्य लक्ष्मी का रूप है उनका, उसका सृजन हुआ था। उसके उपरांत अन्नात प्रजाह यानी प्राण कोटि का सृजन किया था मैया ने। इस सृष्टि में महालक्ष्मी पराक्रम से युक्त होकर, कांति से युक्त होकर भगवान श्रीमन नारायण की दिव्य विभूति में गोचर होती है। पर तत्व जब ब्रह्म के रूप में व्यक्त होता है तब मैया सरस्वती यानी वाक बुद्धि की अधिष्ठात्री देवी बनती है। पर तत्व जब विष्णु होता है तब मैया लक्ष्मी के रूप में दर्शन देती है। देखिए, कर्पूर आरती दी जा रही है मैया को। क्या ही वर्चस्व है, क्या ही श्रृंगार है, क्या ही दीक्षाधारी की प्रज्ञा है अलंकार करते समय। परतत्व जब महेश्वर व्यक्त होते हैं तब मैया उनकी अर्धांगिनी यानी अर्धनारीश्वर के रूप में देह या भौतिक शक्ति की अधिष्ठात्री देवी बनती है। यानी मैया के त्रिकरण यानी वाक, मन, शारीरिक भावों में दर्शन देती है। मैया का यही रूप त्रिकरण शक्ति रूप है। लक्ष्मी मैया की साधना करते जाएंगे तो सुख संपन्नता से युक्त बनेंगे। श्री वैकुंठ में महालक्ष्मी श्री महाविष्णु की निरंतर सेवा करती है। श्री शब्द महालक्ष्मी का असाधारण नाम है। उसके अन्यान्य अर्थ भी पाए जाते हैं। అప్పటప్పటికిని అద్దము నీ మోము కంటే అపురూపమా, అద్దము చూచే వేలే అప్పటప్పటికిని అద్దము నీ మోము కంటే అపురూపమా, ఒత్తిక తామర విరిని ఒత్తేవు కన్నులా, ఒత్తిక తామర విరిని ఒత్తేవు కన్నులా, దగ్గరి కన్నుల కంటే కమలము ఘనమా, గద్దరి కన్నుల కంటే కమలము ఘనమా, గంధము పూసే వేలే కమ్మని మేనా, ఈ గంధము నీ మేని తావి కంటే నెక్కుడా. బంగారు విట్టే వేలి పడతి నీ మేనింద, బంగారు నీ తను కాంతి ప్రతి వచ్చినా, బంగారు విట్టే వేలి పడతి నీ మేనింద, బంగారు నీ తను కాంతి ప్రతి వచ్చినా, ఉంగరాలేటికి నీ ఒడి కప్పు వేళ, ఉంగరాలేటికి నీ ఒడి కప్పు వేళ, పెంగళి మణులోని వేలిగోర బోలున, పెంగళి మణులోని వేలిగోర బోలున, గంధము పూసే వేలే కమ్మని మేనా, ఈ గంధము నీ మేని తావి
సరివచ్చిన సవరమేటికి నీ జడియు నీ నెరులకు సవరము నీ కొప్పు సరివచ్చిన ఇవల జవులు నీకు నేలే వెంకటపతి సవరని తెమ్మోవి సవి కంటేనా ఇవల జవులు నీకు నేలే వెంకటపతి సవరని కెమ్మోవి సవి కంటేనా గంధము పూసే వేలే కమ్మని మీనా ఈ గంధము నీ మేరి తావి కంటి నెక్కుడా గంధము పూసే వేలే కమ్మని మీనా ఈ గంధము నీ మేరి తావి కంటి నెక్కుడా जयलक्ष्मी वरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम
वीरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी प्रियुरालवै हरिकी बेरसितिवम्मा अम्मा जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी प्रियुरालवै हरिकी बेरसितिवम्मा अम्मा जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी प्रियुरालवै हरिकी बेरसितिवम्मा